श्री हनुमत कवचम् गंधमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभम्। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत परमादरात्। एवं ब्रह्मात्मजं ब्रह्मन्नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधः किं फलं शुभम्। सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच ओम अस्य श्री हनुमद्दिव्यकवच स्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः श्री हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः। मर्कटराडीति कीलकं वज्रकागेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचा। सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनी पुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु यत्नेन नान्यथा। ऊर्ध्वमूर्ध्वात्मनः पातु अधः पातालसाधकः। ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि न मम साधय हों ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातो भालं भालेक्षणः प्रभुः कर्णोपात्युप्रकरणस्यास्तथा क्षिण्यक्षहरं हरः। हनुमान् मे हनुपातु नासिकाङ्ग्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु किङ्किनी भञ्जतस्तनौ। वक्ष्यः पात्वश्मग्नो महोदरमहोदरम् केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्मो नाभश्च निजशक्तिमान् पृष्ठं पातुरणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तपादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तमोह्वाह्यध्वंसी रोमकोपानि पातु मे अन्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायीन दत्तवान् संग्रामे तो महामोह सर्वदा सर्वतो जया। जले ग्रहहरः पातु वने लङ्का वनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदली वनमन्दिरः। हनुमत कवचं यस्तु पठेद्विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीऋणमोचक मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः
अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्यैहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परे धनदो युवा श्रीहनुमान् रक्षास्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातो भालं पवननन्दनः आञ्जनेयो दृशौ पातो रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातो कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातो भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनीराक्षसेन्द्रजित् ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजमज्जनमदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत परमादरात् एवं ब्रह्मात्मजं ब्रह्मन्नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ओम अस्य श्री हनुमद्दिव्यकवच स्तोत्रमन्त्रस्य अनुष्टुप छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडीति कीलकं वज्रकागेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु यत्नेन नान्यथा
ऊर्ध्वमूर्ध्वात्मनः पातु अधः पातालसाधकः। ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि न मम साधय हों ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णोपात्युप्रकरणस्यास्तथा क्षिण्यक्षहरं हरः। हनुमान् मे हनुपातु नासिकाग्रमनासिजित्। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान्नखायुधः पातु किङ्किणीभञ्जतस्तनौ। वक्ष्यः पात्वश्मग्नो महोदरमहोदरम्। केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्मो नाभश्च निजशक्तिमान्। पृष्ठं पातुरणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः। ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्तपादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तमोह्वाह्यध्वंसी रोमकोपानि पातु मे। अन्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामायीन दत्तवान्। संग्रामे तो महामोह सर्वदा सर्वतो जय। जले ग्रहहरः पातु वने लङ्का वनान्तकृत। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय। ऋणरोगादिदारिद्र्यं ये चान्यैहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति ह्यः परे धनदो युवा। श्रीहनुमान् रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनीराक्षसेन्द्रजित्। ओरो पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजमज्जनमदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः। अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकम्।
हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभम् विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत परमादरात् एवं ब्रह्मात्मजं ब्रह्मन्नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानेति मन्त्रः मर्कटराडीति कीलकं वज्रकागेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्ध्वात्मनः पातु अधः पातालसाधकः ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि न मम साधय हों ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्युप्रकरणस्यास्तथा क्षिण्यक्षहरं हरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मग्नो महोदरमहोदरम् केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मो नाभश्च निजशक्तिमान् पृष्ठं पातुरणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्फलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तपादः पात्वनिषम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तमोह्वाह्यध्वंसी रोमकोपानि पातु मे अन्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायीन दत्तवान् संग्रामे तो महामोह सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः
न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परे धनदो युवा श्री हनुमान रक्षा स्तोत्रम् प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान पातो भालं पवननन्दनः आञ्जनेयो दृशौ पातो रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातो कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातो भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनीराक्षसेन्द्रजित् ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजमज्जनमदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत परमादरात् एवं ब्रह्मात्मजं ब्रह्मन्नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ओम अस्य श्री हनुमद्दिव्यकवच स्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्री हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानेति मन्त्रः मर्कटराडीति कीलकं वज्रकागेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्ध्वात्मनः पातु अधः पातालसाधकः ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि न मम साधय हों ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्युप्रकरणस्यास्तथा क्षिण्यक्षहरं हरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित्
चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मग्नो महोदरमहोदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मो नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तपादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तमोह्वाह्यध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायीन दत्तवान् सङ्ग्रामे तो महामोह सर्वदा सर्वतो जय जले गृहहरः पातु वने लङ्का वनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्यैहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परे धनदो युवा श्रीहनुमान् रक्ष्यास्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजमज्जनमदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत परमादरात् एवं ब्रह्मात्मजं ब्रह्मन्नेतावत् कथयस्व नः
कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्री हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानेति मन्त्रः मर्कटराडीति कीलकं वज्रकागेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मण शोकघ्नो गमनः सर्वदा महान् ऐशान्यामेष सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्ध्वात्मनः पातु अधः पातालसाधकः ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि न मम साधय हों ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्युप्रकरणस्यास्तथा क्षिण्यक्षहरं हरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु किङ्किणीभञ्जतस्तनौ वक्ष्यः पात्वश्मग्नो महोदरमहोदरम् केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मो नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्फलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तपादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तमोह्वाह्यध्वंसी रोमकोपानि पातु मे अन्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायीन दत्तवान् संग्रामे तो महामोह सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीऋणमोचकमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्य तत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्तो जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्
विरिञ्च शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति ह्यः परे धनदो युवा। श्री हनुमान रक्षा स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान पातो भालं पवननन्दनः। आञ्जनेयो दृशौ पातो रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातो कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातो भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनीराक्षसेन्द्रजित्। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजमज्जनमदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्।